सदर्भक्तो निर्भक्तः सजञ्जगुं सनिर्भक्तो निर्भक्तः स्वयं निर्भक्त इति निः भक्तः सजञ्जगं ससजन् विष्माद्विष्माजगं ससजन् विष्मः यन्द्विष्माद्विष्मायन् विष्मा विष्णार्विष्णार्द्विष्मायन् विष्मा विष्णाः विष्मा विष्णार्विष्णार्द्विष्माद्विष्मा विष्णाः क्रमः क्रमा विष्णार्द्विष्माद्विष्मा विष्णाः क्रमः विष्णाः क्रमः क्रमा विष्णार्विष्णाः क्रमास्य क्रमा विष्णार्विष्णाः क्रमासि क्रमास्य क्रमः क्रमास्य भिषस्त्यः भिषस्त्यः क्रमः क्रमास्य भिषस्त्यः अस्य भिषस्त्यः भिषस्त्यःस्य भिषस्त्यः त्रैष्टुभं त्रैष्टुभमभिषस्त्यःस्य भिषस्त्यः त्रैष्टुभम् अभिषस्त्यः त्रैष्टुभं त्रैष्टुभमभिषस्त्यः भिषस्त्यः त्रैष्टुभं छन्दश्छन्दस्त्रैष्टुभमभिषस्त्यः भिषस्त्यः त्रैष्टुभं छन्दः अभिषस्त्येत्यभिषस्ते हा त्रैष्टुभं छन्दश्छन्दस्त्रैष्टुभं त्रैष्टुभं छन्द आच्छन्दस्त्रैष्टुभं त्रैष्टुभं छन्द आ छन्द आच्छन्दश्छन्द आरोहरोहाच्छन्दश्छन्द आरोह आरोहरोहारोहान्तरिक्षमन्तरिक्षकं रोहारोहान्तरिक्षम् रोहान्तरिक्षमन्तरिक्षकं रोहरोहान्तरिक्षमन्वन्वन्तरिक्षकं रोहरोहान्तरिक्षमनो अन्तरिक्षमन्वन्तरिक्षमन्तरिक्षमनुविव्यन्वन्तरिक्षमन्तरिक्षमनुवि अनुविव्यन्वनुविक्रमस्व विक्रमस्व क्रमस्व विविक्रमस्व निर्भक्तो निर्भक्तः क्रमस्व विविक्रमस्व निर्भक्तः क्रमस्व निर्भक्तो निर्भक्तः क्रमस्व क्रमस्व निर्भक्तः स निर्भक्तः क्रमस्व क्रमस्व निर्भक्तः सः निर्भक्तः स निर्भक्तो निर्भक्तः सजञ्जगं स निर्भक्तो निर्भक्तः सजं निर्भक्त इति निः भक्तः सजञ्जगं सजयन् विष्माद्विष्माजगं सजयन् विष्मः यन्द्विष्माद्विष्मायन् विष्मा विष्णार्विष्णार्द्विष्मायन् विष्मा विष्णाः विष्मा विष्णार्विष्णार्द्विष्माद्विष्मा विष्णाः क्रमः क्रमा विष्णार्द्विष्माद्विष्मा विष्णाः क्रमः विष्णाः क्रमः क्रमा विष्णार्विष्णाः क्रमास्य क्रमा विष्णार्विष्णाः क्रमासे क्रमास्य क्रमः क्रमास्य राते जतो क्रमः क्रमास्य राते जतः अस्य राते जतो अस्य राते जतो हन्ता हन्ता राते जतो अस्य राते जतो हन्ता राते जतो हन्ता हन्ता राते जतो हन्ता जागतं जागतकं हन्ता राते जतो हन्ता जागतम् हन्ता जागतं जागतकं हन्ता हन्ता जागतं छन्दश्छन्दो जागतकं हन्ता हन्ता जागतं छन्दः जागतं छन्दश्छन्दो जागतं जागतं छन्द आच्छन्दो जागतं जागतं छन्द आ छन्द आच्छन्दश्छन्द आरोहरोहाच्छन्दश्छन्द आरोह आरोहरोहारोहदिवं दिवगं रोहारोहदिवम् रोहदिवं दिवगं रोहरोहदिवमन्वरदिवगं रोहरोहदिवमनो दिवमन्वनुदिवं दिवमनुविव्यनुदिवं दिवमनुवि अनुविव्यन्वनुविक्रमस्व क्रमस्वव्यन्वनुविक्रमस्व विक्रमस्व क्रमस्व विविक्रमस्व निर्भक्तो निर्भक्तः क्रमस्व विविक्रमस्व निर्भक्तः क्रमस्व निर्भक्तो निर्भक्तः क्रमस्व क्रमस्व निर्भक्तः स निर्भक्तः क्रमस्व क्रमस्व निर्भक्तः सः निर्भक्तः स निर्भक्तो निर्भक्तः सजञ्जगं स निर्भक्तो निर्भक्तः सजं निर्भक्त इति निः भक्तः सजञ्जगं सजयन् विष्माद्विष्माजगं सजयन् विष्मः यन्द्विष्माद्विष्मायन् विष्मा विष्णार्विष्णार्द्विष्मायन् विष्मा विष्णाः विष्मा विष्णार्विष्णार्द्विष्माद्विष्मा विष्णाः क्रमः क्रमा विष्णार्द्विष्माद्विष्मा विष्णाः क्रमः विष्णाः क्रमः क्रमा विष्णार्विष्णाः क्रमास्य क्रमा विष्णार्विष्णाः क्रमासे क्रमास्य क्रमः क्रमोऽसि शत्रो जतश्चत्रो जतोऽसि क्रमः क्रमोऽसि शत्रो जतः असि शत्रो जतश्चत्रो जतो अस्य शत्रो जतो हन्ता हन्ता शत्रो जतो अस्य शत्रो जतो हन्ता
शत्रुजतो हन्ता हन्ता शत्रुजतः शत्रुजतो हन्तारुष्टुभमारुष्टुभगं हन्ता शत्रुजतः शत्रुजतो हन्तारुष्टुभम् शत्रुजत इति शत्रुजतः हन्तारुष्टुभमारुष्टुभगं हन्ता हन्तारुष्टुभं छन्दश्छन्द आरुष्टुभगं हन्ता हन्तारुष्टुभं छन्दः आरुष्टुभं छन्दश्छन्द आरुष्टुभमारुष्टुभं छन्द आच्छन्द आरुष्टुभमारुष्टुभं छन्द आरुष्टुभमित्यानोस्तुभम् छन्द आच्छन्दश्छन्द आरोहरोहाच्छन्दश्छन्द आरोह आरोहरोहारोह दिशो दिशो रोहारोह दिशः रोह दिशो दिशो रोह रोह दिशोऽन्वरु दिशो रोह रोह दिशो नो दिशोऽन्वरु दिशो दिशो न विव्यनु दिशो दिशो न वि अनुविव्यन्वनु विक्रमस्व क्रमस्व व्यन्वनु विक्रमस्व विक्रमस्व क्रमस्व विविक्रमस्व निर्भक्तो निर्भक्तः क्रमस्व विविक्रमस्व निर्भक्तः क्रमस्व निर्भक्तो निर्भक्तः क्रमस्व क्रमस्व निर्भक्तः स निर्भक्तः क्रमस्व क्रमस्व निर्भक्तः सः निर्भक्तः स निर्भक्तो निर्भक्तः स जञ्जकं स निर्भक्तो निर्भक्तः स निर्भक्त इति निः भक्तः स जञ्जकं स विष्माजकं स विष्मः यन् विष्माद्विष्मायन् विष्णा विष्णार्विष्णो विष्मः विष्म इति द्विष्मः अक्रन्ददग्निरग्निरक्रन्ददक्रन्ददग्निस्तनजन् स्तनजन् अग्निरक्रन्ददक्रन्ददग्निस्तनजन् अग्निस्तनजन् स्तनजन् अग्निरग्निस्तनजन्निवेव स्तनजन् अग्निरग्निस्तनजन्निव स्तनजन्निवेव स्तनजन् स्तनजन्निभद्यौर्जौरिव स्तनजन् स्तनजन्निभद्यौः विभद्यौर्जौरिवे भद्यौः क्षाभक्षाभद्यौरिवे भद्यौः क्षाम जौः क्षाभक्षाभद्यौर्जौः क्षाभारेरिहद्रेरिहत्क्षाभद्यौर्जौः क्षाभारेरिहत् क्षाभारेरिहद्रेरिहत्क्षाभक्षाभारेरिहद्वीरुधो वीरुधोरेरिहत्क्षाभक्षाभारेरिहद्वीरुधः रेरिहद्वीरुधो वीरुधो रेरिहद्रेरिहद्वीरुहः समञ्जन् समञ्जन् वीरुधो रेरिहद्रेरिहद्वीरुहः समञ्जन् वीरुधः समञ्जन् समञ्जन् वीरुधो वीरुधः समञ्जन् समञ्जन्निति समञ्जन् सद्यो जज्ञानो जज्ञानः सद्यः सद्यो जज्ञानो विविजज्ञानः सद्यः सद्यो जज्ञानो जज्ञानो विविजज्ञानो जज्ञानो विहिः विजज्ञानो जज्ञानो विहिः विहिः विविः वेगं हि विविः हि वेगं हि मिद्ध इद्ध ईगं हि मिद्धः ईमिद्ध इद्ध ईमि मिद्ध अक्षदक्षदिद्ध ईमि मिद्ध अक्षत् इद्ध अक्षदक्षदिद्ध इद्ध अक्षदाक्षदिद्ध इद्ध अक्षदा अक्षदाक्षदक्षदा रोदसी रोदसी आक्षदक्षदा रोदसी आरोदसी रोदसी आरोदसी भानुना भानुना रोदसी आरोदसी भानुना रोदसी भानुना भानुना रोदसी रोदसी भानुना भाति भाति भानुना रोदसी रोदसी भानुना भाति रोदसी इति रोदसी भानुना भाति भाति भानु